इदं सुरूपं तथा वा कलत्रं यशश्चारुचित्र धनं मेरुतुल्यम् मनश्चेन लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किम् उद्भवः सुन्दरः सुन्दो रत्ननाभः सुलोचनः अर्को वाजसनः शृङ्गी जयन्तः सर्वविद्यैः उद्भवः उत्कृष्टो भवो यस्य सः उद्भवः इति विग्रहः भवशब्देन जन्म उच्यते। तर्हि यस्य जन्म उत्कृष्टं वर्तते अवतारग्रहणादिरूपं जन्म यस्य उत्कृष्टं वर्तते स भगवान् उद्भवः इति स्तूयते। भूधातोः अप् प्रत्यये भवः इति शब्दः उत इत्युपसर्गः तथा च पूर्वोक्ते अर्थे अयं शब्दः योजयितुं शक्यते। उद्भवाय नमः। सुन्दरः इति तदनन्तरं सर्वातिशयी सौन्दर्यम् अस्य वर्तते सौभाग्यशाली रमणीयः इत्यर्थे सुन्दरः इति स्तूयते। सुदिशोभायाम् इति धातोः रप्रत्ययः सुन्दरः नुमागमो भवति। सुन्दरः सुन्दराय नमः। सुन्दः इति तदनन्तरं सु उनत्ति दयया आर्द्री भवति इति सुन्दः। उन्दी क्लेदने इति धातुः ततः अच् प्रत्यये उन्दः इति लभ्यते। सु उन्दः सुन्दः। सु इत्युक्ते सम्यक्, उनत्ति इत्युन्दः। सु उनत्ति उनत्ति इत्युक्ते दयया आर्द्री भवति सम्यक् आर्द्री भवति इति सुन्दः। ततो गत्वा करुणाकरः इति तात्पर्यं। करुणाकरः करुणामयः भगवान् इति तात्पर्यं। सुन्दाय नमः। रत्ननाभः इति तदनन्तरं रत्नवत् शोभमाना नाभिर्यस्य सः रत्ननाभः। रत्नवत् शोभमाना नाभिः यस्य भगवतः वर्तते सः रत्ननाभः। रत्ननाभाय नमः। सुलोचनः सुन्दरे लोचने शोभने लोचने यस्य सः सुलोचनः। लोचनदर्शने इति धातोः करणे ल्युट् प्रत्यये लोचनम् इति शब्दो भवति। नयनम् इत्यर्थः। एवञ्च सुन्दरनेत्रः इति भगवान् स्तूयते। अथवा लोचनलोचने इति धातोरेव भावे लुट् प्रत्ययं कुर्मः तेन लोचनशब्देन ज्ञानम् इत्यर्थो लभ्यते। तर्हि शोभनम् उत्कृष्टं ज्ञानं यस्य वर्तते सः सुलोचनः इति भवति। भगवान् इत्थमपि स्तोतुं शक्यते। सुलोचनाय नमः। तदनन्तरम् अर्कः इति अर्च्यते इत्यर्कः। सर्वैरपि भक्तैः अर्च्यते इति अर्कः। अर्चधातोः कर्मणि घञ् प्रत्ययः कुत्वं भवति अर्चः इति लभ्यते। अथवा अर्क्यते स्तूयते इति वा अर्कः। अर्कस्तवने इति अन्यो धातुः। इत्थमपि रूपं निष्पादयितुं शक्यते। एवञ्च स्तूयमानः अर्च्यमानो वा यः भगवान् सः अर्कः इत्युच्यते। वाजसनः इति तदनन्तरं तत्र वजगतौ इति धातोः ण्यन्तं कृत्वा अनन्तरं घञ् प्रत्ययः कर्तव्यः। अनन्तरं षणुदाने इति कश्चित् धातुः। षणुदाने तर्हि दाता इत्यर्थो भवति। वाजस्य सनः वाजसनः। षणुदाने इति धातोः अच् प्रत्यये तनः इति शब्दो भवति। वाजस्य सनः वाजसनः वाजस्य दाता इति लभ्यते। वाजशब्देन अन्नम् उच्यते। एवञ्च अन्नदाता इति वाजसनः इति शब्दस्य अर्थो भवति। वाजसनाय नमः। शृङ्गी इति श्रुधातोः नुम् गन् प्रत्यये नुमि च कृते शृङ्गम् इति भवति। शृङ्गम्। शृङ्गशब्दस्य अर्थस्तु विषाणम् इति लोके प्रसिद्धः अर्थः। शृङ्गी शृङ्गमस्य अस्ति इति शृङ्गी इति। मत्स्यरूपिणः भगवतः मत्स्यावताराभिप्रायेण
इदं योजनीयं मत्स्यरूपिणः भगवतः उत्कृष्टं शृङ्गं वर्तते इति कथायां शृणुमः। तेन शृङ्गी इति भगवान् स्तूयते। अतिशायने इनि प्रत्ययः शृङ्गिणे नमः। जयन्तः इति तदनन्तरं देवानां जयहेतुः जयति इति जयन्तः। सज्जनानां जयहेतुः जी धातोः कर्तरि झच् प्रत्ययः अथवा करणे वा प्रत्ययः झोन्तः इत्यनेन अन्तादेशो भवति, तेन जयन्तः इति लभ्यते। जयन्ताय नमः। सर्वविजयी इत्येकं नाम अथवा जयी इति अन्यं नाम। जयी इत्युक्ते जयवान् इति। सर्वविच्चासौ जयी च सर्वविज्जयी एकं पदम् इति पक्षे। सर्वं वेत्ति इति सर्ववित्। सर्ववेदनरूपो जयः। सर्वं यः वेत्ति सः जयति। विदधातोः क्विपि सर्ववित् इति उपपदसमासे सर्ववित् इति भवति। सर्वं वेत्ति इति सर्ववित्। सर्वविज्जयिने नमः इति। जयी इत्यत्र इनि प्रत्ययः ताच्छील्यार्थे इनि प्रत्ययः। प्रत्येकं पदद्वयम् इति पक्षे सर्वविदे नमः जयिने नमः। परन्तु सर्वविद् इति पदं पूर्वमेव आगतम् इति कृत्वा औनरूप्यवारणाय सर्वविज्जयी इति एकं पदं कृत्वा व्याख्यानं कृतम्।